ఓం జపాకుసుమసంకాశం విభజం పద్మహస్తకం సింధూరాంబరమాల్యం చ రక్తగంధానులేపనం మాణిక్యరత్నఖచితసర్వాభరణభూషితం సప్తాశ్వరథవాహంతు మేరంచైవ ప్రదక్షిణం దేవాసురవరైర్వంద్యం ఖునభిః పరిసేవితం ధ్యాయేత్ పఠేత్ సువర్ణాభం సూర్యస్య కవచం ముదా घृणिः पातु शिरो देशे सूर्यः पातु ललहटकम् आदित्योलोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मनिः द्वादशात्माकटिं पातु सविता पातु सखिनी ऊरु पातु सुरश्रेष्ठो जारुणी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः पादौ दिनमणिः पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्समुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय सरक्तचूर्णं सुसवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमवहत्रे प्रशस्तनादं भगवन् प्रसीद श्रीपद्मिनी संज्ञाच्छाया उषा समेत सवितृसूर्यनारायणस्वामिने नमः प्रार्थनापूर्वक साष्टांग